सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। अष्टमस्य श्लोकस्य व्याख्यानमेव प्रवर्तते। स्मृतिसंशयविपर्ययाणां साक्षिचैतन्याश्रयत्वनियमात् अहङ्कारस्य च प्रमाणजन्यज्ञानाश्रयत्वनियमात् प्रमात्वेनैव तत्कार्यतावच्छेदात् अप्रमात्वावच्छेदेन च अविद्याया एव कारणत्वात्। अत्र कस्मिंश्चित् मते वस्तुतः वार्तिककारमते अविद्योपहितं चैतन्यं साक्षिचैतन्यम् इति स्वीक्रियते। वस्तुतः साक्षिणः लक्षणं प्रक्रियानुसारेण भिद्यते। साक्षी नाम कः इति पृष्टे सति वेदान्ते अयमेव साक्षी इति एकमेव लक्षणं नास्ति। प्रक्रियानुसारेण साक्षिणः लक्षणं भिद्यते। तस्मात् वार्तिककाररीत्या अविद्योपहितं चैतन्यं साक्षी इत्युच्यते। तदनुसृत्यैव अयं नियमोऽपि आचार्यैरभिधीयते। स्मृतिसंशयविपर्ययाणां साक्षिचैतन्याश्रयत्वनियमात्। तत्र साक्षी नाम कः इति चेत् अविद्योपहितं चैतन्यं साक्षिचैतन्यम्। प्रमात्रचैतन्यं किम् इति चेत् अन्तःकरणोपहितं चैतन्यं प्रमात्रचैतन्यम् इति साक्षिणः प्रमातुश्च भेदः। अविद्योपहितं चैतन्यं साक्षिचैतन्यम्, अन्तःकरणोपहितं चैतन्यं प्रमात्रचैतन्यम् इति भेदः। इदानीं प्रमाभिन्नानि यानि ज्ञानानि सन्ति, प्रमाभिन्नानि ज्ञानानि इत्युक्ते अप्रमाभूतानि ज्ञानानि। तानि कानि इति चेत् त्रीणि वर्तन्ते। सिद्धान्तरीत्या त्रीणि वर्तन्ते। स्मृतिः, संशयः, विपर्ययः इति। एतानि त्रीणि प्रमाभिन्नानि ज्ञानानि। एतेषां ज्ञानत्वं वर्तते किन्तु प्रमात्वं नास्ति। कुतः प्रमात्वं नास्ति इति चेत् प्रमाणजन्यत्वं नास्ति। स्मृतिः प्रमाणजन्या भवति वा इति चेत् न भवति। स्मृतिः संस्कारजन्या भवति। तत् संस्कारं कथं जातम् इति चेत् तत् पूर्वस्मात् ज्ञानात् जातम् इति वक्तव्यं भवति। तज्ज्ञानं कीदृशम् इति न वक्तुं शक्यते।
क्वचित् तज्ज्ञानं प्रमा भवेत्, क्वचित् अप्रमा अपि भवेत्। किन्तु पूर्वं यत् ज्ञानम् अभूत् तत् संस्कारं जनयति। तत् संस्कारजन्यं ज्ञानं स्मृतिः। इत्युक्ते स्मृतेः प्रमाणजन्यत्वं नास्ति। तस्मात् स्मृतिः अप्रमा इत्युच्यते। तथैव संशयोऽपि, संशयः प्रमाणजन्यं वा इति चेत् न। तथैव विपर्ययः, विपर्ययः इत्युक्ते विपरीतं ज्ञानं, भ्रमः इत्युच्यते। भ्रमात्मकं ज्ञानम् अपि प्रमाणजन्यं न भवति, तत्तु दोषजन्यं भवति। एतानि ज्ञानानि सिद्धान्तरीत्या अंतःकरणे नोत्पद्यन्ते, अंतःकरणवृत्तिरूपाणि न भवन्ति। किं तर्हि इति चेत् एतानि अविद्यावृत्तिरूपाणि भवन्ति। स्मृत्यादीनि अविद्यावृत्तिरूपाणि भवन्ति। इति चेत् अविद्या एव तेषाम् उपादानम् इति वक्तुं शक्यते। या अविद्यावृत्तिः, अविद्यावृत्तिः इत्युक्ते अविद्यायाः परिणामः। तस्मात् तस्य उपादानं किम्, उपादानकारणं किम् इति चेत् अविद्या एव तस्य उपादानम्। यः यस्य परिणामः तस्य उपादानं तदेव भवति। यः घटः मृदः परिणामः तस्य घटस्य उपादानं किं, मृदेव। तथैव या वृत्तिः अविद्यायाः परिणामभूता तस्याः वृत्तेः उपादानम् अपि अविद्या एव भवति इति कृत्वा स्मृतिसंशयविपर्ययाणाम् उपादानं किम्, अविद्या। तस्मात् तेषाम् आश्रयभूतं चैतन्यं किम् इति चेत् अविद्योपहितं चैतन्यम् एव तेषाम् आश्रयः। एतेषाम् उपादानम् अविद्या। तस्मात् अविद्योपहितं चैतन्यं तेषाम् आश्रयो भवति। यथा मम शिरसि व्यथा वर्तते चेत् तस्याः व्यथायाः आश्रयः कः? इदं शिरः यस्य उपाधिर्भवति सः अस्याः शिरोवेदनायाः अपि आश्रयो भवति इति वक्तुं शक्यते। तथैव यस्मात् अविद्या एतेषाम् उपादानं भवति तस्मात् अविद्योपहितं तच्चैतन्यं यत् साक्षी इत्युच्यते, साक्षिचैतन्यम् इत्युच्यते, तत् साक्षिचैतन्यम् एव संशयादीनाम् आश्रयो भवति इत्युच्यते सिद्धान्ते। अपि च प्रमायां किं भवति? प्रमा इत्युक्ते प्रमाणजन्यं ज्ञानं। या प्रमा भवति
प्रमा नाम काचिद् अंतःकरणवृत्तिः। प्रमा नाम प्रमात्मिका वृत्तिः अंतःकरणे उत्पद्यते इत्यभ्युपगम्यते। प्रमा अंतःकरणे उत्पद्यते इति चेत् अंतःकरणं प्रमायाः उपादानं भवति इत्यायाति। यदि अंतःकरणं प्रमायाः उपादानं तर्हि तस्याः प्रमायाः आश्रयः कः इति चेत् अंतःकरणोपहितं चैतन्यम्। अंतःकरणोपहितं चैतन्यं प्रमायाः आश्रयो भवति इति वक्तुं शक्यते। प्रमायाः उपादानभूतम् अंतःकरणं, तस्य तदन्तःकरणोपहितं यत् चैतन्यं वर्तते तत् तस्याः प्रमायाः आश्रयो भवति इत्युच्यते। तदेवात्रोक्तं स्मृतिसंशयविपर्ययाणां साक्षिचैतन्याश्रयत्वनियमात् इति। अहङ्कारस्य च, अहङ्कारशब्देनात्र अन्तःकरणमेव विवक्षितं। प्रमाणजन्यज्ञानाश्रयत्वनियमात् अहङ्कारः प्रमाणजन्यज्ञानाश्रयो भवति, ज्ञानस्य आश्रयो भवति इत्युक्ते उपादानं भवति इत्यभिप्रायः। अहङ्कारः अंतःकरणं प्रमाणजन्यज्ञानानाम् इत्युक्ते प्रमात्मिकानां वृत्तीनाम् आश्रयो भवति अहङ्कारः। प्रमात्वेनैव तत्कार्यतावच्छेदात्। अंतःकरणस्य अहङ्कारस्य यत् कार्यं वर्तते तस्य कार्यस्य अवच्छेदकः अंतःकरणस्य यत् कार्यं वर्तते तस्मिन् कार्ये कार्यता अस्ति। यथा घटे घटत्वं वर्तते तथैव कार्ये कार्यता अस्ति। अंतःकरणस्य यानि कार्याणि सन्ति तेषु कार्येषु या कार्यता अस्ति तस्याः कार्यतायाः अवच्छेदकः कः इति चेत् प्रमात्वम्। प्रमात्वम् एव तस्य कार्यस्य कार्यतायाः अवच्छेदको भवति। इत्युक्ते प्रमात्वावच्छिन्न कार्यतावच्छिन्न कार्यं प्रति अंतःकरणस्य कारणत्वं भवति। अवगम्यते खलु? प्रमात्वावच्छिन्न कार्यत्वावच्छिन्न कार्यं प्रति अंतःकरणस्य कारणत्वं भवति। दृष्टान्तो वक्तव्यः वा? कथं? यथा मृदः
घटो भवति। मृत् कारणं, घटः कार्यम्। घटः कार्यम्। घटे कार्यत्वं वर्तते। यस्मात् घटः कार्यं तस्मात् घटे कार्यं वर्तते। कस्मिंश्चित् आपणे घटाः सन्ति। तत्र सः आपणिकः ब्रूते, अस्मिन् आपणे मृण्मयानि वस्तूनि विक्रीयन्ते इति। मृण्मयानि वस्तूनि अस्मिन् आपणे विक्रीयन्ते इति सः आपणिको ब्रूते। मृण्मयानि वस्तूनि इत्युक्ते किम्? मृदः कार्यभूतानि इत्यर्थः। मृत्कार्यभूतानि वस्तूनि विक्रियन्ते इति। मृत्कार्यभूतानि कीदृशानि वस्तूनि विक्रियन्ते इति पृच्छते चेत् सः ब्रूयात् घटाः विक्रियन्ते इति। केवलाः घटाः विक्रियन्ते इति। अन्यानि मृत्कार्याणि अत्र न विक्रियन्ते। मृदः अन्यत् किमपि कर्तुं शक्यते। डित्थादिकम् अपि मृदः निर्मातुं शक्यन्ते, किन्तु तानि वस्तूनि अस्मिन् आपणे न विक्रीयन्ते, किन्तु घटाः एव अत्र विक्रीयन्ते इति सः ब्रूते। तदा किमायाति? तस्मिन् आपणे मृत्कार्याणि विक्रीयन्ते, अपि च घटाः एव विक्रीयन्ते इति चेत् घटावच्छिन्नानि मृत्कार्याणि तत्र विक्रीयन्ते इति भवति। घटत्वावच्छिन्नानि, तेषु सर्वेषु मृत्कार्येषु घटत्वं वर्तते। कुतः? तस्मिन् आपणे घटाः एव सन्ति इति कृत्वा तस्मिन् आपणे घटाः एव विक्रीयन्ते। तस्मात् तेषु सर्वेषु कार्येषु घटत्वं वर्तते। यदि सर्वेष्वपि कार्येषु घटत्वं वर्तते तर्हि घटत्वावच्छिन्नं कार्यत्वं भवति। तेषां कार्याणां यत् कार्यत्वं वर्तते तत् कार्यत्वं घटत्वेन अवच्छिन्नं भवति इति कृत्वा घटत्वावच्छिन्नकार्यत्वावच्छिन्नानि मृत्कार्याणि तस्मिन् आपणे सन्ति इति वक्तुं शक्यते। घटत्वावच्छिन्नकार्यत्वावच्छिन्न कार्याणि मृत्कार्याणि इत्युक्ते घटाः इत्येव अभिप्रायः। तस्मिन् आपणे विक्रीयन्ते इति वक्तुं शक्यते। तथैव अत्रापि प्रमायाः न अहङ्कारस्य यानि कार्याणि सन्ति तानि सर्वाणि कार्याणि प्रमात्मकानि भवन्ति। प्रमात्मकानि भवन्ति, प्रमारूपाणि भवन्ति इति कृत्वा अंतःकरणस्य कार्याणां या कार्यता अस्ति तस्याः कार्यतायाः अवच्छेदकं किं भवति? प्रमात्वम् इति।
कुतः सर्वेष्वपि कार्येषु प्रमात्वं वर्तते। यदि सर्वेष्वपि कार्येषु प्रमात्वम् इष्टं तर्हि कार्याणि प्रमात्वावच्छिन्नानि इति वक्तुं शक्यते। यथा तत्र आपणे वर्तमानाः घटाः, आपणे वर्तमानानि मृत्कार्याणि घटत्वावच्छिन्नानि इत्युक्तं। कुतः सर्वाण्यपि कार्याणि सर्वेष्वपि कार्येषु घटत्वं वर्तते इति कृत्वा कार्यत्वं घटत्वेन अवच्छिन्नम् इत्युक्तम्। तथैव अत्रापि अहङ्कारस्य कार्याणि प्रमात्वेन अवच्छिन्नानि इष्टानि इत्युक्ते सर्वाण्यपि कार्याणि प्रमाः एव भवेयुः इत्येतदस्माकम् इष्टम् इत्यभिप्रायः। प्रमात्वेनैव तत्कार्यतावच्छेदात्। तत्कार्यता इत्युक्ते अहङ्कारकार्यता। अहङ्कारस्य कार्यतायाः प्रमात्वेन अवच्छेदस्य इष्टत्वात् इत्यभिप्रायः। अहङ्कारकार्यतायाः प्रमात्वम् अवच्छेदकं भवति इत्यायाति। इत्युक्ते प्रमात्वावच्छिन्नं कार्यं प्रति, प्रमात्वावच्छिन्नं कार्यं प्रति अहङ्कारः उपादानं भवति। अप्रमात्वावच्छेदेन च अविद्याया एव कारणत्वात्। अप्रमात्वावच्छेदेन अविद्यायाः कारणत्वात् इत्युक्ते अविद्यायाः यानि कार्याणि सन्ति तानि अप्रमात्वेन अवच्छिन्नानि भवन्ति। अत्र अप्रमात्वम् इत्युक्ते प्रमाभिन्नत्वम् इत्यभिप्रायः। प्रमाभिन्नं प्रमायाः भिन्ना अप्रमा इति अन्यार्थेनन्यप्रयोगः। अप्रमात्वावच्छेदेन च अविद्यायाः एव कारणत्वात्। एवं नियमः सिद्धान्तिना अभ्युपगम्यते। अतएव अनाप्तवाक्यादिजन्यपरोक्षविभ्रमः अपि अविद्यावृत्तिरेव इत्यभ्युपगमो वेदान्तविदाम्। अतः एव यस्मात् सर्वाः अप्रमाः अविद्यावृत्तयः भवन्ति इत्यभ्युपगम्यते। तस्मात् अनाप्तवाक्यादिजन्यपरोक्षविभ्रमः कदाचित् विभ्रमः अपि द्विविधो भवति। विभ्रमः इत्युक्ते भ्रमः एव, भ्रान्तिः। भ्रान्तिरपि द्विविधा भवति। एका परोक्षभ्रान्तिः, अपरा अपरोक्षभ्रान्तिः। अपरोक्षभ्रान्तिरित्युक्ते यथा केनचित् शुक्तौ रजतम् अनुभूयते, शुक्तौ यद् रजतम् अनुभूयते सा रजतभ्रान्तिः परोक्षा भवति वा अपरोक्षा भवति वा इति चेत् सा अपरोक्षा भवति। कुतः? अस्माभिः साक्षादेव तत्र रजतम् अनुभूयते, प्रत्यक्षेण अनुभूयते इति कृत्वा सा अपरोक्षभ्रान्तिः।
किन्तु क्वचित् परोक्षभ्रान्तिरपि भवति। तत् कदा भवति इति चेत्, सा कदा भवति इति चेत्, यदि कश्चन अनाप्तः किञ्चित् वचनं ब्रूते, कश्चन अनाप्तः इत्युक्ते तस्य वाक्यं प्रमाणं न भवति, तस्य वाक्यम् अप्रमाणं भवति। तादृशः पुरुषः अनाप्तः इत्युच्यते। यस्य वाक्यं प्रमाणं भवति इत्युक्ते यः यथार्थवक्ता आप्तः इत्युच्यते शास्त्रेषु। यः यथार्थं ब्रूते सः आप्तः, यः अयथार्थवक्ता सः अनाप्तः इत्युच्यते। यदा वयं किञ्चित् अनाप्तस्य वचनं शृण्मः तदा अस्माकं मनसि अपरोक्षा भ्रान्तिरुदेति, न परोक्षा भ्रान्तिः उदेति। कथं कश्चन देशान्तरादत्र आगच्छति, अमेरिकादेशादागच्छति अथवा अन्यस्मात् कस्माश्चित् देशादत्र आगच्छति। अस्माभिः सः देशः अस्ति वा न वा इत्येव न ज्ञायते। सः अस्मान् वदति, मया कश्चित् देशो दृष्टः, तस्मिन् देशे कश्चित् जन्तुर्वर्तते, तस्य नाम एकशृङ्गः इति। एकशृङ्गो नाम कश्चित् जन्तुर्वर्तते इति ब्रूते। तस्य एकः शृङ्गो वर्तते, ललाटमध्ये एकः एव शृङ्गः तस्य भवति इति। एकशृङ्गो नाम कश्चन जन्तुः तस्मिन् देशविशेषे वसति इत्यस्मान् ब्रूते। तदा यदि वयं तं विश्वसिमः तदा किं भवति? अस्माकं मनसि परोक्षभ्रमः उदेति। तत्र तादृशः जन्तुर्वर्तते इत्यस्माकं मनसि भ्रमः आयाति। ईदृशः भ्रमः परोक्षभ्रमः। कुतः? अस्माभिः तद्देशमपि न दृष्टं, तस्मिन् देशे कीदृशः जन्तुर्वर्तते इत्येतदपि अस्माभिर्न दृष्टं, किन्तु श्रुतमेव, श्रवणादेव, वाक्यश्रवणादेव तादृशं ज्ञानम् अस्माकं ज्ञातं। तज्ज्ञानं यथार्थविषयं न भवति इति कृत्वा भ्रमात्मकं ज्ञानं भवति। ईदृशः भ्रमः परोक्षभ्रमः इत्युच्यते। इदानीम् अस्य परोक्षभ्रमस्य विषये शङ्का भवति। परोक्षभ्रमः कथं जायते? परोक्षभ्रमस्य जनने अस्माकम् अन्तःकरणस्य अपेक्षा अस्ति। अन्तःकरणं विना परोक्षभ्रमः उत्पत्तुं न शक्यते। कुतः? परोक्षभ्रमस्य प्राप्त्यर्थं, परोक्षभ्रमस्य जननार्थं अस्माभिः
तस्य अनाप्तस्य वाक्यं श्रोतव्यं भवति। आदौ अनाप्तस्य वाक्यं श्रोतव्यं भवति। यदा अनाप्तस्य वाक्यं शृण्मः तदा तेन उच्चारितानां वर्णानां ज्ञानम् अस्माकं मनस्येव भवति। तेन उच्चारितानां वर्णानां ज्ञानं तज्ज्ञानं प्रमारूपमेव भवति। अयम् ईदृशं वर्णं ब्रूते, उच्चरति, इदं ज्ञानं प्रमारूपमेव भवति। तदर्थम् अंतःकरणम् अपेक्षितं भवति इति कृत्वा तस्य वाक्यश्रवणे अस्माकम् अंतःकरणम् उपयुज्यते। तस्मात् तज्जनितं ज्ञानम् अपि अंतःकरणवृत्त्यात्मकं भवति वा इति चेत् तज्जनितं ज्ञानम् अस्माभिरन्तःकरणवृत्तित्वेन न स्वीक्रियते इति सिद्धान्ती ब्रूते। यद्यपि तत्र अंतःकरणम् अपेक्षितं, तस्य ज्ञानस्य जनने अंतःकरणम् अपेक्षितमस्ति, अंतःकरणं विना अनाप्तवाक्यस्य श्रवणम् अपि न कर्तुं शक्यते। तस्मात् तत्र अंतःकरणम् अपेक्षितं वर्तते। तथापि यदा तज्ज्ञानं जायते तत् ज्ञानम् अंतःकरणवृत्तिरूपं न भवति, किन्तु अविद्यावृत्तिरूपमेव भवति। कुतः? अस्माकं तादृशः नियमः अस्ति। अप्रमात्मकं ज्ञानं प्रति अविद्यायाः एव उपादानत्वम् अस्माभिः स्वीकृतम् इति कृत्वा तादृशभ्रमे अपि अंतःकरणस्य उपादानत्वम् अस्माभिर्न स्वीक्रियते। यद्यपि तत्र अंतःकरणम् उपयुज्यते तस्य ज्ञानस्य जनने, तथापि यत् या वृत्तिर्भवति, अप्रमात्मिका या वृत्तिर्भवति, सा अंतःकरणाश्रिता न भवति, किन्तु अविद्याश्रिता एव भवति इत्यभिप्रायः। अतएव अनाप्तवाक्यादिजन्यपरोक्षविभ्रमे अपि अविद्यावृत्तिरेव इति अभ्युपगमः वेदान्तविदाम्। तादृशविभ्रमे अपि अपरो अविद्यावृत्तिरेव विभ्रमः अपि, विभ्रमेपि इति न, विभ्रमः अपि अनाप्तवाक्यादिजन्यपरोक्षविभ्रमः अपि अविद्यावृत्तिरेव इति वेदान्तविदाम् अभ्युपगमः। एवं वयं वेदान्तिनः अभ्युपगच्छामः। तत्र अंतःकरणवृत्तिजनकसामग्री संभवे अपि प्रमात्वाभावावरोधेन अंतःकरणस्य असामर्थ्यात्। इदानीं कश्चन एवं पृच्छेत्, इयं वृत्तिः अंतःकरणवृत्तिरूपा इति कुतः नाभ्युपगम्यते? कुतः? तस्मिन् समये अंतःकरणवृत्तिजनक सामग्रीणां सत्वमस्ति। अंतःकरणवृत्तेः जनने या सामग्री अपेक्षिता, सा सर्वापि सामग्री तस्मिन् अस्ति। यथा वाक्यस्य श्रवणं,
वाक्यस्य श्रवणम् एतत् सर्वम् अन्तःकरणेन एव क्रियते। तदानीम् अन्तःकरणम् अप्यस्ति, ज्ञानजननार्थं वाक्यश्रवणम् अपि तदा भवति। तस्मात् अन्तःकरणवृत्त्यर्थं या सामग्री अपेक्षिता सा सामग्री तत्र वर्तते इति कृत्वा तत्र अन्तःकरणवृत्तिः कुतो नाभ्युपगम्यते इति चेत् तत्र अन्तःकरणवृत्तिजनकसामग्री सम्भवे अपि यद्यपि ईदृश्याम् अप्रमायाम् अन्तःकरणवृत्तिजनसामग्री वर्तते, तथापि प्रमात्वाभावावरोधेन तस्यां प्रमात्वं नास्ति इत्यनेनैव हेतुना अन्तःकरणस्य असामर्थ्यात् तादृश्याः वृत्त्याः जनने अन्तःकरणस्य सामर्थ्यं नास्ति। सामग्र्याः सत्त्वेपि अप्रमायाः उत्पादने अन्तःकरणस्य सामर्थ्यम् अस्माभिर्नाङ्गीक्रियते। तस्मात् तत्र अविद्यावृत्तिरेव अस्माभिरभ्युपेयते। नामादिषु ब्रह्माध्यासस्तु इच्छाधीनतया भ्रमप्रमाविलक्षणा मनोवृत्तिरेव कामादिवत्। इदानीम् उपासनायां यत् कल्पनं भवति, यथा नाम ब्रह्मेत्युपासीत इत्यस्ति, नाम्नि ब्रह्मदृष्टिः, ईदृशी दृष्टिः प्रमा वा भ्रमः वा इति चेत् आचार्यैरुच्यते ईदृशी वृत्तिः, ईदृशी दृष्टिः प्रमा अपि न भवति, भ्रमः अपि न भवति। कुतः प्रमा न भवति? प्रमा न भवति कुतः? विषयबाधात्। तत्र विषयस्य बाधो भवति। नाम ब्रह्म न इति वयं जानीमः, तस्य बाधकज्ञानम् अस्माकं वर्तते। यथा शालग्रामे विष्णुबुद्धिः, अयं शालग्रामः कश्चन शिलाविशेषः इति अस्माकं प्रत्यक्षं भवति। तस्मात् शालग्रामः विष्णुः इति बुद्धिः प्रत्यक्षेण बाध्यते। तस्मात् शालग्रामो विष्णुरिति बुद्धिः प्रमा न भवितुमर्हति। तथैव भ्रमः अपि न भवितुमर्हति। कुतो न भ्रमः इति चेत् शालग्रामः विष्णुः इति बुद्धिः कदा क्रियते? यदा अस्माभिः भेदः ज्ञायते। यदा भेदः अस्माकं ज्ञातं तदैव शालग्रामे विष्णुबुद्धिः क्रियते। भेदे अज्ञाते सति न क्रियते। इत्युक्ते तत्र भेदः आवृतो न तिष्ठति। तत्र शालग्रामस्य स्वरूपम् आवृतं तिष्ठति चेत् भ्रमः इति वक्तुं शक्यते। यथा शुक्तौ यदा रजतबुद्धिर्भवति तदा शुक्तेः स्वरूपम् आवृतं तिष्ठति। इयं शुक्तिः न रजतम् इति तस्मिन् समये अस्माभिर्न ज्ञायते, भ्रान्तिकाले अस्माभिर्न ज्ञायते।
तदैव सः भ्रमः इति वक्तुं शक्येत। किन्तु अत्र यदा शालग्रामे विष्णुबुद्धिं कुर्मः तदा तस्मिन् समये शालग्रामस्य स्वरूपम् आवृतं न तिष्ठति, अपि च शालग्रामस्य विष्णोश्च भेदोऽपि अस्माकम् अनावृत एव भवति इति कृत्वा ईदृशी बुद्धिः भ्रमः इत्यपि वक्तुं न शक्यते। तस्मादेव तत्र भ्रमप्रमाविलक्षणा काचिद्वृत्तिरङ्गीक्रियते। नामादिषु ब्रह्माध्यासस्तु, नामादिषु ब्रह्मादि अध्यासः, ब्रह्मादि दृष्टिः, शास्त्रोक्ता काचित् दृष्टिः उपासनार्थम् इच्छाधीनतया, ईदृशी दृष्टिः अस्माकम् इच्छाधीना भवति। ज्ञानम् इच्छाधीनं न भवति, प्रमा अपि इच्छाधीना न भवति, अप्रमा अपि इच्छाधीना न भवति। किन्तु इयं दृष्टिः अस्माकम् इच्छाधीना भवति, पुरुषतन्त्रा भवति, न तु वस्तुतन्त्रा। इच्छाधीनतया भ्रमप्रमाविलक्षणा मनोवृत्तिरेव कामादिवत् भ्रमप्रमाविलक्षणा मनोवृत्तिः इत्यभ्युपगम्यते। तस्मात् अस्याः मनोवृत्तिरेव इति उक्तं खलु, अविद्यावृत्तिर्न, मनोवृत्तित्वेनैव स्वीक्रियते। अत्र नियमस्य भङ्गो न भवति। कुतः? इयं भ्रमः अपि न, प्रमा अपि न। अस्माकं नियमः कीदृशः इति चेत् ज्ञानविषये एव तादृशः नियमः आसीत्। प्रमाभूतं ज्ञानं प्रति अंतःकरणं कारणं भवति, भ्रमात्मकं ज्ञानं प्रति न अप्रमात्मकं ज्ञानं प्रति अविद्यायाः कारणत्वम् इति ज्ञानविषये अस्माकं तादृशः नियमः आसीत्। किन्तु इयं प्रमाभ्रमविलक्षणा काचित् मनोवृत्तिः इत्युक्ते अस्य ज्ञानत्वं नास्ति। ज्ञानविलक्षणा वृत्तिः अंतःकरणे उदेति इत्यभ्युपगमे अस्माकं कापि हानिर्नास्ति। मनोवृत्तिरेव कामादिवत् तदुक्तं, तत् आचार्यैरप्युक्तं वर्तते। अस्मिन् विषये वृद्धसम्मतिः आचार्यैः प्रदर्श्यते। तदुक्तम् अत एव चोदनाजन्यत्वात् मानसी क्रिया एव सा न ज्ञानम् इति। अत एव, तस्मादेव चोदनाजन्यत्वात्, अत एव इत्यस्य अर्थः चोदनाजन्यत्वादिति। चोदनाजन्यत्वादिति इत्युक्ते विधिजन्यत्वादिति इत्यभिप्रायः। विहितत्वादिति। ज्ञानं विधातुं न शक्यते, ज्ञाने विधिर्न संभवति। किन्तु उपासनायां विधिः संभवति। कुत्र विधिः संभवति? क्रियायां विधिः संभवति, ज्ञाने विधिर्न संभवति।
नाम्नि ब्रह्मदृष्टिः चोदनाजन्या भवति, विधिजन्या भवति। तस्मात् मानसी क्रिया एव सा। नामादिषु ब्रह्मदृष्टिः काचित् क्रिया। कीदृशी क्रिया इति चेत् मानसी क्रिया, न ज्ञानम् इति एतद् वृद्धैः अपि उक्तं वर्तते। एतेन तर्कस्यापि मनोवृत्तित्वं व्याख्यातम्। एतेनैव सर्वासाम् अप्रमाभूतानाम् अविद्यावृत्तित्वं, ज्ञानानाम् अविद्यावृत्तित्वं। किन्तु यज्ञानभिन्नं, या ज्ञानभिन्ना वृत्तिरस्ति तस्याः मनोवृत्तित्वस्वीकारे दोषः नास्ति। एतेन इत्युक्ते ज्ञानभिन्नानां वृत्तीनां मनोवृत्तित्वस्वीकारे सति, मनोवृत्तित्वावगमे सति तर्कस्यापि मनोवृत्तित्वं, तर्कः इति कश्चन पदार्थो वर्तते। तर्कः इत्युक्ते व्याप्यारोपेण व्यापकारोपस्तर्कः इति तर्कसंग्रहे पठ्येत। तत्र अप्रमा त्रिधा उक्ता वर्तते। संशयः, विपर्ययः, तर्कः इति। संशयः ज्ञायते, विपर्ययः अपि ज्ञायते, भ्रमः। तृतीयः तर्कः इत्यस्ति। तर्कः इति, तर्कः अपि अयथार्थज्ञानम् इति स्वीकृतं वर्तते। तत्र अयथार्थज्ञानेषु तर्कः अपि परिगणितो वर्तते तर्कसंग्रहे। तर्कः नाम व्याप्यारोपेण व्यापकारोपः इत्युच्यते। यथा कश्चन अनुमानं प्रयुङ्क्ते, पर्वतो वह्निमान् धूमात् यथा महानसम् इति कश्चन अनुमानं प्रयुङ्क्ते। तदा पूर्वपक्षी ब्रूयात्, पर्वते धूमः भवतु, वह्निः नास्ति इति चेत् धूमः अस्तु, वह्निर्मास्तु इति पूर्वपक्षी ब्रूयात्। धूमे सत्यपि वह्निः अस्ति इति कथं वक्तुं शक्यते इति चेत् तदा सिद्धान्ती तत्र तर्कं प्रयोजयति। किं करोति इति चेत् यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति। यदि वह्निः न स्यात् तर्हि धूमोऽपि न स्यात् इति वाक्यं प्रयोजयति। अस्मिन् वाक्ये किं भवति? व्याप्यारोपः क्रियते। आदौ व्याप्यारोपः क्रियते। व्याप्यं किं? व्याप्यमित्युक्ते वह्न्यभावः। वह्न्यभावः व्याप्यो भवति, धूमाभावः व्यापको भवति। इत्युक्ते यत्र यत्र
धूमाभावः तत्र तत्र वह्न्यभावः। एवं यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः। यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः। यत्र यत्र धूमः तत्र तत्र वह्निः इति अन्वयव्याप्तिः। यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः अपि स्यात्। यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः इति व्यतिरेकव्याप्तिः। अस्यां व्यतिरेकव्याप्तौ व्याप्यं किम्? वह्न्यभावः व्याप्यः। व्यापकं किम्? धूमाभावः व्यापकः। यथा अन्वयव्याप्तौ किं भवति? अन्वयव्याप्तौ यत्र यत्र धूमः तत्र तत्र वह्निः इत्यत्र व्याप्यं किम्? धूमः व्याप्यो भवति। व्यापकं किं? वह्निः व्यापकं भवति, व्यापको भवति। तथैव यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः इत्यत्र वह्न्यभावः व्याप्यो भवति, धूमाभावः व्यापको भवति। यत् पूर्वमुच्यते तत् व्याप्यं, यदनन्तरमुच्यते तद् व्यापकम् इति अस्माभिः सामान्यतया अवगन्तुं शक्यते, सरलतया अवगन्तुं शक्यते। तस्मात् अत्र यदा पूर्वपक्षी ब्रूते वह्निरस्तु न धूमः अस्तु वह्निर्मास्तु इति यदि पूर्वपक्षी ब्रूते, तदा वयं ब्रूमः यदि वह्निर्नास्ति, यदि वह्निर्नास्ति इति यदा वदामः तदा किं कुर्मः? व्याप्यस्य आरोपणं कुर्मः। व्याप्यस्य आरोपः क्रियते। व्याप्यः कः? वह्न्यभावः। यद्यपि अस्मिन् पर्वते वह्निरस्ति वयं जानीमः, किन्तु पूर्वपक्षिणं प्रति बोधनार्थं वयं वह्न्यभावस्य आरोपं कुर्मः। कञ्चित् कालं वह्निर्नास्ति इति कल्प्यताम् इति अयम् आरोपः। यदि वह्निर्नास्ति इति कल्प्यते तर्हि किं कल्पनीयं भवति? धूमाभावोऽपि कल्पनीयं भवति। वह्न्यभावे धूमाभावः इति व्यापकारोपः। व्याप्यारोपेण व्यापकारोपः अस्माभिः क्रियते। यदि वह्न्यभावः अस्ति तर्हि अत्र धूमाभावोऽपि स्यात्, किन्तु धूमः अस्माभिः दृश्यते। इति वयं पूर्वपक्षिणं वदामः। ईदृशः आरोपः तर्कः इत्युच्यते। तदा सः अवगच्छति अस्मिन् पर्वते वह्न्यभावः भवितुं नार्हति, तस्मात् वह्निरस्ति इति पूर्वपक्षी तदा अवगच्छति। एवं पूर्वपक्षिणं प्रति बोधनार्थं वयं व्याप्यारोपेण व्यापकारोपं कुर्मः। व्याप्यारोपपूर्वकं व्यापकारोपं कुर्मः।
अयमेव तर्कः इति शास्त्रे उच्यते। वस्तुतः नैयायिकैः तर्कः अपि अयथार्थज्ञानत्वेन स्वीकृतो वर्तते, किन्तु इदानीं सिद्धान्ती ब्रूते अयं तर्कः अपि ज्ञानं न भवति। प्रमः वा प्रमा वा अप्रमा वा न भवति। अप्रमा कुतो न भवति इति चेत् अयं तर्कः अपि अस्माकम् इच्छाधीनो भवति। वयं स्वेच्छया तत्र व्याप्यस्य आरोपं कुर्मः। वस्तुतः वयं जानीमः तत्र वह्निरस्ति इति, तथापि वयम् इच्छया तत्र वह्न्यभावस्य आरोपं कृत्वा धूमाभावस्य आरोपं कुर्मः। तस्मात् तर्कः अपि अस्माकम् इच्छाधीना काचित् मानसीक्रिया एव भवति। यथा नामादिषु ब्रह्मबुद्धिः मानसीक्रिया अस्मदिच्छाधीना भवति, तथैव तर्कः अपि अस्माकम् इच्छाधीना काचित् मानसीक्रिया भवति। तस्मात् तर्कस्यापि मनोवृत्तित्वं व्याख्यातं भवति इति सिद्धम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।